ॐ यस्य निःश्वासितं वेदः यो वेदेभ्योऽखिलं जगत् तमहं निर्महं वन्दे विद्यातीर्थमहेश्वरम्। नमो नमः। यः वयं ऋग्वेदस्य द्वितीयमण्डलस्य प्रथमसूक्तस्य मन्त्रं पठन्तः। अद्य वयं तस्य सूक्तस्य अग्रे मन्त्रान् पठामः। चतुर्थमन्त्रमस्ति हरि ओम त्वमग्ने राजा वरुणो ऋतव्रतस्त्वं मित्रो भवसि दस्म इड्यः त्वमर्यमा सत्पतिर्यस्य सम्भुजं त्वमशो विदथे देवभाजयुः त्वमग्ने राजा वरुणो धृतव्रतस्त्वं मित्रो भवसि दस्म इड्यः त्वमर्यमा सत्पतिर्यस्य सभुजं त्वमशो विदथे देवभाजयुः। अस्य पदपाठं पश्यामः। त्वम् अग्ने राजा वरुणः धृतव्रतः त्वं मित्रः भवसि दस्म इड्यः त्वम् अर्यमा सत्पतिः यस्य समभुजं त्वम् अंशः विदथे देवभाजयुः। अस्मिन् मन्त्रे सायणाचार्य किं कथ्यते? हे अग्ने त्वं यतः धृतव्रतः, धृतव्रत इत्यस्य को अर्थः? धारितकर्म असि, अतः त्वं वरुणः राजा असि। यतः दस्मः, दस्म इत्युक्ते किं? शत्रूणाम् उपक्षयिता। ईड्यः, ईड्य इत्युक्ते शत्रूणामपि शमनकर्ता। ईड्य इत्युक्ते स्तुत्यश्च। अतः मित्रः एतन्नामको देवः त्वम् असि। हे अग्ने त्वम् अस्माकं मित्रः असि। यतः सत्पतिः, सत्पति इत्युक्ते सतम् अभिमत प्रदानेन पालयिता सा सत्पतिः। अतः त्वम् आर्यमा भवसि। दातृत्वं च अर्यम्णो लिङ्गनम्। अर्यम्येति किं? तमाहुर्ददाति, तमस्य विनाशं करोति सा अग्निः। यस्य अर्यम्णः दानं सम्भुजं सततभुजं व्यापकं भवति सा अग्निः। यद्वा यस्य धनं सम्भुजं, सम्भुजम् इत्यस्य को अर्थः? सम्भुजम् इत्युक्ते सम्यक् भोगाय, सम्यक् रूपस्य उपयोगाय साधुगृहीतॄणां सा सभुजं। तथा च तम अंशः, अंश इत्युक्ते सूर्यं मृत्युनन्तरभूतम् एतन्नामको देवः असि। तादृशं हे देव विदथे, विदथे इत्युक्ते अस्मिन् अस्मदीययागे भाजयेयुः। भाजयेयुः अर्थात् फलानां भाजयितारः त्वम् असि। अस्माकं यागे आगत्य फलं प्रदातुं। हे अग्ने अस्मदीय यागे भाजयेयुः अर्थात् फलानां भाजयितारः प्रापयितासि। हे अग्ने त्वम् असि, अर्थात् अस्मिन् यागे त्वं यदा आगच्छति तदा अस्माकं यज्ञः परिपूर्णः। अग्रे पठामः। त्वम् अग्ने त्वष्टा विदधे सुवीर्यं त्वं ग्रावो मित्रमहासजात्यं त्वमाशु हेमारर्ये सन्ध्यं त्वं नरा सर्धो अशि पुरुवशुः पुरुवशुः। त्वमग्ने त्वष्टा विधते सुवीर्यं तव ग्रामो मित्रमहासजात्यं त्वमाशु हेमादरिषे स्वास्थ्यं त्वं नरा शर्धो अशि पुरुवशुः
अस्य पदपाठं पश्यामि। त्वम् अग्ने त्वष्टा विधत्ते सुवीर्यं तव ग्रामः मित्रमहः सजात्यम् त्वम् आशु हेम ररिषे सुअश्व्यं त्वं नरां शर्धः अशि पुरुवशुः। हे अग्ने त्वष्टा फलस्य साधु संपादयिता तं विधते परिचरते जनाय सुवीर्यं। सुवीर्यम् इत्युक्ते किं? शोभनवीर्यं। शोभनवीर्य वीर्यवान् भव। तथा च तद्धनहेतुर्भवसि। ग्रावः इत्युक्ते कः? ग्रावः यः स्तुतिवाचा सन्ति तेषां नाम किं? ग्रावः। ता तव स्वभूताः हे मित्रमहः हितकारितेजा सजात्यम् अस्माकं बान्धवं भजसा इत्यर्थम्। अर्थात् हे अग्ने त्वम् अस्माकं सजात्यमसि। हे अग्ने आशु हेम। आशु हेम इत्युक्ते कः? आशुः प्रेरयिता। त्वं स्वस्यं शोभनाश्वसमूहपेतं फलं ददासि सा अग्निः। आशु इत्युक्ते या प्रेरित करोति सः आशुः। स्वस्यं शोभन समूहपेतं या फलं ददाति सा अग्निः। हे अग्ने पुरुवशुः। पुरुवशु इत्युक्ते किं? प्रधानभूतं त्वं नराणां शर्धं बलस्थानीयसि। हे अग्ने त्वं नराणां मध्ये प्रधानमसि। किमर्थमसि? बलस्थानीयसि। तेन कारणेन त्वं प्रधानभूतं धनं नराणां ददातु इति। अस्मिन् मन्त्रे भाष्यकारं कथ्यते कि हे अग्ने त्वं यज्ञ सम्पादयितासि तथा च अस्माकं मित्रसि तथा च आशुषेम। अर्थात त्वम् अस्माकं प्रेरयिता। कस्य कृते प्रेरयिता? धन इत्यादिकस्य। तथा च पुरुवशु। पुरुवशु इत्युक्ते प्रधानभूतं नराणां। तथा शर्धा इत्युक्ते बल इत्यादिकं ददासि सः अग्निः। अग्रे त्वमग्ने रुद्रो असुरो मही दिवस्त्वं शर्धो मारुतं रक्ष ईशिषे त्वं वातैरुरैर्णयासि संगयस्त्वं पूषा विधतः पाशिनुत्मना। त्वमग्ने रुद्रो असुरो महो दिवस्त्वं शर्धो मारुतं वृक्ष ईशिषे त्वं वातैरुणैर्यासि संगयस्त्वं पूषा विदतः पाशिनुत्मना। अस्य पदपाठं पश्यामः। त्वम् अग्ने रुद्रः असुरः महः दिवः त्वं शर्धः मारुतं वृक्ष ईशिषे त्वं वातैरुणै यासि समगयः त्वं पूषा विधतः पाहिनुत्मना। भाष्यं पठामः।
हे अग्ने त्वं महो दिवः महतोद्युलोकात्। मह इत्युक्ते महतोद्युलोकात् त्वं द्युलोके असि। उपलक्षणमेतत् लोकत्रयात् त्वं द्युलोके असि। अग्रे असुरः शत्रूणां निरसिता रुद्रः असि। रुद्रवत् शत्रूणां संहारं करोति सः। रु इत्युक्ते कः? रु इति दुःखं, दुःख हेतुर्वा दुःखस्य यः शमनं करोति सः रु इति। अर्थात् पाप इत्यादिस्य तस्य शमनं करोति सः। तस्य द्रावयिता एतन्नामकः देवः कः असि? अग्निः असि। रुद्रो वा एष यदग्निः। 33 संहितायाम् एकं मन्त्रमस्ति, तत्र अस्ति रुद्रो वा एष यद् अग्निः। अर्थात् विश्वादिस्वग्नेः रुद्रशब्देन व्यवहारात्। अर्थात् अग्ने कृते रुद्रशब्दस्य प्रयोगमपि तस्मिन् मन्त्रे अस्ति। यद्वा त्वं रुद्रः इति किं? रौति मम निष्ट्वा नरा दुःखे पतिष्यन्ति रुद्रः। रौति अर्थात् नराणां दुःखस्य यः पालयति, दुःखस्य यः निवारणं करोति सः अग्निः। तादृशः अस्ति। रुद्रो रौतीति सतः निरुक्ते अस्ति। रुद्रो रौतीति सतः इति निरुक्ते यास्काचार्यम् उक्तवान्। तथा महो महतोद्युलोकस्य संबंधी असुरः असि। असुरवरं तस्य दाता आदित्यरूपस्य त्वम् असि। असुराणां समनकर्ता सः असि। अग्नेर्द्युलोक संबन्धस्थिरत्वम् उत वा दिवो असुरस्य मन्म इति मन्त्रेण सायणाचार्यम् उक्तवान्। किम्? उत वा दिवो असुराय मन्म। अर्थात तथा त्वं मारुतं सरतः इति किं? मरुत समूह रूपं बलमसि। हे अग्ने त्वं मरुत समूहं रूपं बलमसि। वायुरूपश्च त्वम् असि इत्यर्थः। एवं अग्न्यादि वायुरूपत्वं वृक्षः अन्नस्य हविर्लक्षणं त्वम् ईशिषे। ईशिषे अर्थात् ईश्वरो भवसि। हे अग्ने त्वम् अन्नस्य हविर्लक्षणस्य वा ईशिषे अर्थात् तस्य शिवैतारः। यस्माद्देवं तस्माद्ग्रहरूपः आवासभूतः सन् यासि प्राप्नोसि यावग्रहम्। अर्थात यस्माद्देवं गृहरूपम् आवासभूतं सासि साग्निः। यद्वा अरुणैर्गमनशीलैर्वातवायुभिः नुन्न शयाचिवने। अर्थात् त्वं पूषा। पूषा इत्यस्य को अर्थः? सर्वस्य पोषकः, सर्वेषां मनुष्याणां पोषकः सः अग्निः। क्षिप्रं त्वना आत्मना अनुग्रह्य स्वबुद्ध्या विदतः परिचरतो यजमानान् पासि रक्षसि सा अग्निः। अस्मिन् मन्त्रे अग्निः किं किं करोति इति भाष्यकारम् उक्तवान्। अग्रे पठामः। त्वमग्ने द्रविणोदा आरं कृते त्वं देवः सविता रत्नधा असि। त्वं भगो नृपते वस्व ईशिषे त्वं पायुर्दमे यस्तमे विधत। त्वमग्ने द्रविणोदा अरं कृते त्वं देवः सविता रत्नधा असि। त्वं भगो नृपते वस्व ईशिषे त्वं पायुर्दमे यस्ते विधत। त्वम् अग्ने द्रविणदा अरं कृते त्वं देवः सविता
रत्नधाः असि त्वं भगः नृपते वस्वः ईशिषे त्वं पायुः दमे यः ते अभिधत। भाष्यं पश्यामः। हे अग्ने त्वम् अरं कृते त्वमालङ्कुर्वते कस्य यजमानाय द्रविणोदाः। द्रविणोदा इत्यस्य को अर्थः? द्रविणोदाः इत्युक्ते धनस्य दाता असि। हे अग्ने त्वं यजमानाय धनं ददासि। देवः इत्यस्य को अर्थः? देव इत्युक्ते द्योतमानः सविता सर्वस्य सत्कर्मसु प्रेरकः। सत्कर्मस्य प्रेरकः का अस्ति? सविता। त्वं रत्नधा अस्य को अर्थः? रमणीयानां धनानां मणिमुक्तादीनां धारयिता कः अस्ति? अग्नि। तथा हे नृपते, नृपते इत्यस्य को अर्थः? नृपाणां पालकः अग्ने त्वं भगः भजनीयः सन् वस्वः। वसु इत्युक्ते किं? वसु इति धनस्य नाम। ईशिषे यजमानः धनवान् भवतुम् अर्हति। कस्य? केन आशीर्वादेन? अग्नेः आशीर्वादेन यजमानः धनस्य सामर्थ्यो भवतुम् अर्हति। यः यजमानः दमे इत्युक्ते यज्ञगृहे ते त्वाम् अभिधत परिचारयति तस्य त्वं पालकः असि। हे अग्ने त्वं यजमानस्य पालकः असि। अग्रे पठामः। त्वमात्वामग्ने दम आविष्पतिं विषस्त्वं राजानं सुविदत्रमिन्यते त्वं विश्वानि स्वनीकपत्यसे त्वं सहस्राणि शतादश प्रति त्वामग्ने दम आविष्पतिं विषस्त्वं राजानं सुविदत्रमिन्यते त्वं विश्वानि स्वनीकपत्यसे त्वं सहस्राणि शतादश प्रति। पदपाठं पश्यामः। त्वाम् अग्ने दमे विष्पतिं विषः त्वां राजानं द्वित्रं रिञ्जते त्वं विश्वानि सुअनीकः पत्यसे त्वं सहस्राणि शतादश प्रति। हे अग्ने विषपतिम् इति किं? यजमानानां पालकः त्वं। विष इत्युक्ते यजमानः। दमे इत्युक्ते किं? यजमानस्य स्वकीय यज्ञगृहे या आसादयन्ति सा अग्निः। उपसर्गवशोऽद्या क्रिया अद्याहार अत्र अस्ति। तथा कृत्वा राजानं दीप्यमानं श्रूयत्रं सौभर्ज्ञानम् अस्मद् अनुकूलश्चेतस्कं सुधनं वा त्वां वृञ्जते प्रसादयन्ति। कः प्रसादयन्ति? अग्निः प्रसादयन्ति। यत एवं ततो हे स्वनीक शोभनज्वालारूपसेन त्वं विश्वानि सर्वाणि पश्यन्तु। हविशेषम् इति का पश्यन्तु? हविषां पश्यन्तु। विश्वेषां हविषाम् आजय सोमपुरोडासादीनाम् ईश्वरो भवसि। ईश्वरनाम तत् किं? पतिभावचरसि त्वं। तथा च हे अग्ने त्वं तु सहस्राणि इत्युक्ते का? शतानि दश एतत्संख्याकानि प्रति एतत्संख्यानाम् अभिमतसाधनानां च तैर्यत् फलं भवति तत्त्वया लभ्यते इति अस्मिन् मंत्रे यजमानः अग्ने कृते प्रार्थयति। हे अग्ने सत्सहस्र गुणं यज्ञस्य फलं मां ददातु।